नमस्ते प्रिय प्रेक्षकाः। अत्र श्री वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायात् समुद्धृतः षष्ठतमः श्लोकः अहमत्र पठामि। बन्धुरात्मान्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेदात्मैव शत्रुवद्। अथ श्लोकस्य पदच्छेदः। बन्धुः आत्मा आत्मनः तस्य येन आत्मा एव आत्मना जितः अनात्मनः तु शत्रुत्वे वर्तेद आत्मा एव शत्रुवत्। अनन्तरम् अन्वयः। येन आत्मना एव आत्मा जितः तस्य आत्मनः आत्मा बन्धुः तु अनात्मनः आत्मा एव शत्रुत्वे शत्रुवत् वर्तते। अन्ते श्लोकस्य सारांशश्च। देहेन्द्रियादि संघातरूपम् आत्मानं जितस्य ज्ञानिनः आत्मा एव अस्य बन्धुः अज्ञानिनः तु आत्मा एव शत्रुवत् आचरति च। धन्यवादः।